तदन्वेष्टव्यं दहराकाशान्तरवर्तिनः अन्वेषणे आदौ दहराकाश एव अन्वेष्टव्यः। तो एवं यद तस्मिन् यदन्तस्तदन्वेष्टव्यम् इति उक्त्वा तत्र दहराकाशस्यपि अभ्युपास्यत्वम् अंजसैव सिद्ध्यति। तो न किमपि पृष्ठविधिः न कापि पृष्ठविधिः न किमपि आक्षिप्तम्। अस्मिन् दहर विद्या प्रकरणे अथ य इहात्मानम् अननुविद्य भजन्ति एतांश्च सत्यकामान् तेषां सर्वेषु लोकेषु कामचारो भवति इति वाक्यं फलविशिष्टोपासना विधायकम्। अस्य फलं किं दहर विद्याया उपासनायाः सर्वेषु लोकेषु कामचारः भवति। तो तत्र वाक्यम इति वाक्यम फल विशेष विशिष्टोपासना विधायकम। तत्र द्विप्रकारा उपासना भवति। एकस्तु स्वात्मा भेदेन अभ्युपगतौ पर्यवसेयत्वात् अभ्युपगतौ पर्यवसेयत्वेन उपास्यत्वम्। तत्र न विस्मर्तव्यं यत् पाशुपतमते अन्यत्रापि वैष्णवादिषु इव इहापि शिवार्गमणदीपिका मते उपासना उपास्य ब्रह्म जिज्ञास्य ब्रह्मणोः भेदः नास्ति। जिज्ञास्य ब्रह्म एव उपास्य ब्रह्म, उपास्य ब्रह्म एव जिज्ञास्य ब्रह्म। किंतु यथा वेदांतेषु तत्र तु भूतो हि ब्रह्म धर्म ब्रह्म पुरुष व्यापार तत्र भूतो हि धर्म पुरुष उपास्यः नैदं यदिदमुपास्यते उपास्य ब्रह्मणः जिज्ञास्य ब्रह्मणा कश्चित् सम्बन्धः एव नास्ति। तत्र यत् एकान्ततः ब्रह्मनिष्ठा अद्वैतनिष्ठा वेदान्तिनः भवन्ति तेषां मते सदादिविशिष्टः जगज्जन्मादि हेतु ब्रह्म ब्रह्म एव न भवति, स तु विशिष्टः ईश्वरः भवति। किन्तु आगमिकानां मते आराध्य ब्रह्मपरत्वात् उत्तरमीमांसायाः आराध्यपरत्वात् उत्तरमीमांसायाः आराधनापरत्वात् पूर्वमीमांसायाः आराधनाराध्ययोः भेदः न विद्यते। अतः एव उपास्यत्वेन निर्देशोऽस्ति। आत्मानम् इति दहराकाशस्य सत्यान् कामान् इति तदन्तरवर्तिनः परमप्रेमास्पदतया सकलभोग्यसमानस्य परमानन्दस्य चोपास्यत्वेन निर्देशो अस्तु इति न काचित् न्यूनता। तस्मिन् यद् तत्र लोकस्य फलं किं प्रोक्तं सर्वलोकेषु कामचारः भवति। तो येषु कामचारः भवति अत्र काम यथा अन्यत्र प्रोक्तम् उपनिषदादौ यं यं लोकं मनसा संविभाति विशुद्धसत्त्वः कामयति तांश कामान् पर्याप्तकामस्तु कृतात्मनस्तु इहैव सर्वे प्रविलीयन्ते कामाः अन्ये सकामभिर्जायते तत्र तत्र सकामभिर्जायते तद्वत् यतो हि यत्किमपि बाह्याकाशे विद्यते तत्सर्वं हृदयाकाशे विद्यते। तर्हि यद् बाह्याकाशे यं यं कामम् अनुसृत्य आत्मज्ञः यं यं कामम् अनुसरति तं तं कामं प्राप्नोति। तद्वत् हृदयाकाशेऽपि यं यं कामम् इच्छति सर्वेषु लोकेषु तस्य कामचारः भवति। यस्तु एकान्ततः किं परमेश्वरम् अभ्युपजिगमिषति अभ्युपगन्तुमिच्छन्ति इच्छति तस्य स तु निर्विण्णः एकान्ततः निर्विण्णः यः केवलं परमेश्वरे परमप्रेमास्पदत्वं मनमानः इतरकामेभ्यः निर्विण्णः सन् स तु तमेव प्राप्नोति। परमानन्दस्य परमप्रेमास्पदतया सकलभोग्य समानस्य परमानन्दस्य चोपास्यत्वेन निर्देशो अस्तु इति न काचित् न्यूनता। तदन्वेष्टव्यं तदवाव विजिज्ञासितव्यम् इति न उपासना विधिः। अत्रास्मिन् तव्यत् इत्यनेन उपासना विधिपरत्वं न सूच्यते। एकत्र विधिद्वय वैयर्थ्यात् विजिज्ञासितव्यम् अन्वेष्टव्यं तद् विजिज्ञासितव्यं वा अन्वेष्टव्यं वा तत्र किं करणीयं। यत्र विधिद्वयं वर्तते तत्र उभयोः एक एव तावत् अनुष्ठेयं भवति जिज्ञास्यं वा भवति यद्वा तत्र उपास्यत्वं वा भवति अन्वेष्टव्यं वा भवति।
तो न उपासना विधि एकत्र विधिद्वयस्य द्वयवैयर्थ्यात् किंतु उपासना विधि अर्थाक्षिप्ते तद विचार रूपे तदन्वेषणे वा उपासना फल रूपे साक्षात्कारे च विधि स्वरूपम अर्थवाद वाक्यम। उपासना फल रूपम तत्र अन्वेष्टव्यम विजिज्ञासितव्यम अन्वेष्टव्यम यदि तत्र भवति अन्वेष्टव्यम इति पक्षे उपासना फल रूपे साक्षात्कारे अन्वेष्टव्यम यतोहि यह फलादीनि अन्विषन् स वनं प्रव्रजति कंदमूलादीन तो तद्वत् हृदयाकाशम स अन्वेष्टव्यः अन्वेषणं क्रियते उपासितव्यम उपासनायां हृदयाकाशान्तर्वति परमेश्वरे परम प्रेमास्पदत्वं निदधानः यत्तम अनुसरति तेन तु अंतर्वर्ती फलान् उपेक्षा तेभ्यः निर्विण्णः सन् एव तत्कर्तुं शक्यते। अतएव अन्वेष्टव्यम और उपासितव्यम इति विधिद्वयोः विधिद्वयवैयर्थ्यं न प्रसक्तम्। किंतु उपासना विधि अर्थाक्षिप्ते तद्विचार रूपे तदन्वेषणे वा उपासना फल रूपे तत्साक्षात्कारे च विधि रूप समर्थवाद वाक्यम। स्पष्टं भवति भवति जी? नैव स्वामीचरण न भवति। तदन्वेष्टव्यम एकः पक्षः तदुपासितव्यम द्वितीयः पक्षः विजिज्ञासितव्यम। तो विजिज्ञासम तस्य जिज्ञासा जिज्ञास्य ब्रह्मणः भवति विजिज्ञासा अभ्युपगति अभ्युपगमार्थम् अन्वेष्टव्यं भवति फलाभिसन्धि सहितम् अन्वेषणम्। अतएव विधिद्वये सति अपि वैयर्थ्यं न भवति कस्यापि विधेः। न चार्थवादे यावदुपास्य गतं तस्य सर्वस्यापि ग्रहणनियमः। तो यदि अर्थवादः भवति रोचनार्था फलश्रुतिः अर्थवादः तत्र किमपि जनान् प्रेरयितुं जिह्वागुडीयन्यायेन यद्वा जिह्वागुडीयन्यायः भवति ये पयादौ पाययितव्ये पाययितव्ये पाययितुं चूडावर्धनादि वचनवत् तत् अर्थवाक्येन तत्र प्ररोचयितुं प्ररोचनार्थं तत्र उच्यते ये तत्र उच्यते उपासना अन्वेष्टव्यम उपासना फलेन प्रेरितः सन् और उपासना समकालिकः चित्तैकाग्र्यम् और निर्वेदम चित्तैकाग्र्यं संपाद्य चित्तैकाग्र्यं संपाद्य और ये तत्र उपासना फलेभ्यः निर्विण्णः सन् विजिज्ञास्यते तद विजिज्ञासितव्यम्। तो यदि अस्य फलेन दहर उपासना दहराकाश उपासनया एवं फलं भवति इति ज्ञात्वा तावदैक फलस्य फलाभिसन्धि सहितं यद् भवति तद् उपासना भवति तेन जिज्ञासा न भवति। जिज्ञासायाम् अधिकारः फलेभ्यः निर्विण्णस्यैव भवति। नाचार्थवादवाक्ये यावदुपास्यं तस्य सर्वस्यापि ग्रहणनियमः और द्रव्य देवता विशिष्ट याग विधि अर्थवादानां केवल द्रव्य विषयाणां य आत्मनो वा उपदख्यदत्ताम् अग्नौ प्रागृह्णात् ततो जस्तु पर संभवत् इत्यादीनां केवल देवता विषयाणाम् अग्निं वा एतस्य शरीरं गच्छति सोमं रसा इत्यादीनां बहुलम् उपलम्भेत तद्वद् अस्यापि अर्थवादस्य अनन्तरस्य उपास्य विषयत्वोपपत्तेः। अन्यतरस्य उपास्य विषयत्वम् अर्थवादस्य भवति तत्र रोचनार्था फलश्रुतिः तत्फलादि तत्र दहरोपासनया सर्वलोकेषु कामचारः भवति इति केवलं तद्विजिज्ञासितव्यं जिज्ञासायां प्रेरयितुम् एवम् उच्यते। तो अत्र उदाहरणं दीयते मीमांसायाः द्रव्य देवता न च अर्थवादे यावदुपास्य गतं तस्य सर्वस्यापि ग्रहणनीय। उपास्ये यत्किमपि वर्तते तत्सर्वस्य ग्रहणं संपूर्णस्य उपास्य जातस्य ग्रहणं स्यात् इति वक्तुं न शक्यते।
इति ग्रहणनियमः द्रव्य देवता विशिष्ट याग विधि अर्थवादानां द्रव्य देवता विशिष्ट याग विधि अर्थवादानां केवल द्रव्य विषयाणां य स आत्मनो वा अपाम उदख्यदत् तामग्नौ प्रागृह्णात् ततो ततो ततोजः तुतोजस्तु परसंभव इत्यादीनां केवल देवता विषयाणां तत्र अर्थवादः भवति देवता विषयं वा स्यात् द्रव्य विषयः वा स्यात् विशिष्टयाग विषयः वा स्यात् तत् अर्थवादानाम् एते यदि एकस्मिन्नेव वाक्ये सर्वेषामेव अर्थवादानां अन्तर्भावः विद्यते तर्हि केवल देवता विषयाणाम् अग्निं वा इतस्य तत्शरीरं गच्छति सोमं रसम् इत्यादीनां बहुलम् उपलम्भेन तद्वद् अस्यापि अर्थवादः तत्र केवलम् अग्निं वा इतस्य शरीरं गच्छति सोमं वा रस इति मात्रं देवता विषयक अर्थवादस्य एव प्राधान्यं भवति अस्यैव ग्रहणं भवति एवमेव अर्थवाद बहूनां प्राप्तौ अन्यतरस्य उपास्यत्वोपपत्तेः तस्मात् दहराकाश तदन्तरवर्ती च उपास्यः परमेश्वरः इति युक्तम् एव दहराकाशः उपास्यः दहराकाशान्तरवर्ती परमेश्वरः उपास्यः अथवा दहराकाशान्तरवर्ती च उपास्यः चकारेण दहराकाशस्यपि उपास्यत्वं तत्र भङ्ग्या भवत्येव यतोहि तत्र आधाराधेयत्व सम्बन्धात् आधारम् अनुपास्य आधेयम् अनुपास्य आधारम् अनुपास्य आधेये प्रवृत्तिर्न भवति अतएव उपरि उक्तम् अनेन यत् चिदाकाशः परमाकाश एव भगवती उमा भगवती अर्थात चित्शक्तिरूपिणी उमा भवति तया शबलितः परमेश्वरः आधेयः भवति तो आकाशम् उपास्य तस्मिन् आहितं परमेश्वरः अपि उपास्यः भवति अतएव न क्वापि अतएव श्लिष्टं सर्वं श्लिष्टतरम् एवं भूतजीव साधारणः पूर्वपक्षो निराकृतः भूताकाशः निराकृतः जीव साधारण पक्षः निराकृतः अतः परम जीव पक्षोपपादक हेत्वंतरो तु भावन पूर्वकं तन्निराकरणार्थानि सूत्राणि एतावता भूत अत्र पंचमः महाभूतः इतर परामर्शः चिदंबर चिदाकाश सूक्ष्माकाश व्यतिरिक्तः भूताकाश परामर्शः व्यावर्तितः तस्य व्यावर्तन हेतुः असंभवात् अपहत पापमत्वादि गुणानां भौताकाशे अर्थात जड़े आकाशे न संभावनायाः अनुपपत्तेः न भूताकाशः अपितु चिदाकाश एव अंबराकाशः यद्वा किं नाम दहराकाश एव। क्यों जी बॉबी भट्ट जी? जी स्वामी चरण समीचीनम् नहीं स्वामी चरण नायात्यो इतर परामर्शात् स इति चेत् न असंभवात् इतरो जीवः परामृश्यत तो भूताकाश पक्षः निराकृतः इदानीं जीव पक्षः निराक्रियते कथम इतरो जीवः परामृश्यत इति यदि भूताकाशः नास्ति तर्हि तद् व्यतिरिक्तः जीवः एव भूताकाश इत्यस्य भूत इति पदस्य भूत समुदायः प्रायशः जीव इत्यस्य अर्थः भूत समुदायः वा पंचमहाभूतान्तर्वर्ती पंचमः महाभूतः वा इति विवक्षा अस्य महत् बहुशास्त्रार्थः प्रवृत्तः। सुषुप्त्यवस्थावाचक संप्रसाद शब्दः तदवति जीवे वर्तितुं शक्नोति न ब्रह्मणि शरीरात् समुत्थानं च तदाश्रयस्य जीवस्यैव उपपद्यते ब्रह्म प्राप्त्या स्वरूपाविर्भावश्च तस्यैव उपपद्यत इति भावः ननु वस्तु येष संप्रसाद इत्यादौ जीव परामर्शः येष आत्मा इत्यत्र तु तत्प्राप्य ज्योतिष एतत् शब्द परामृष्टस्य आत्मशब्द निर्दिष्टस्य निर्दिष्ट दहराकाशत्व विधानम् इत्याशंक्याः अत इति। अतः ये मूल सूत्रे यत् लिखितं मूल भाष्ये अतः प्रकृताकाशः सैव संभवति इति चेत् न। ये
प्रकृताकाशः पक्षः तात्विकानां वर्तते। रामचंद्र शर्मा महाभागा। एवम् शुद्ध आचार्य। शुद्ध द्वैतवादिनां मते भूताकाश हाँ, एव। एवं। उभयोर् भूत इति इत्यस्य अर्थः जीवसमुदायः और पंचमः महाभूतः इति हम्म उभयत्र एतेषाम् एव पूर्वपक्षः। एवं। तो अपहत पापमत्वादि गुणानां तत्र संभवात् भूताकाशः पक्षः न भवति। अतः परमेश्वर तत्र भंग्या जीव पक्षः अनेन ये किं भवति किं ये तत्र प्रसंगात् जीव पक्षः अपि अत्र उपस्थापितम् इतरो जीवः परामृश्यत इति। ब्रह्म प्राप्त्या स्वरूपाविर्भावश्च तस्यैव उपपद्यते तस्य जीवस्य। ननु अस्तु स एव संप्रसादः इत्यादौ जीवपरामर्शः येष आत्मा इत्यत्र तु तत्प्राप्यस्य ज्योतिष एतत् शब्दपरामृष्टस्य आत्मशब्दनिर्दिष्ट धराकाशत्व विधानम् इत्याशङ्क्याः अत इति। येष इत्यादौ निर्दिष्टस्य एव अग्रे येष इत्यनेन प्रतिनिर्देशो युक्त इति भावः। अच्छा, इत्र भूताकाश इति तु शुद्धद्वैतवादिनां मतं, जीव इति पक्षः विशिष्टाद्वैतवादिनां पक्षः। ननु वस्तु य एष सम्प्रसादः इत्यादौ जीवपरामर्शः स एष इत्यादौ निर्दिष्टस्य एव अग्रे येष इत्यनेन प्रतिनिर्देशो युक्ता इति भावः तस्मिन् असंभवात् इति। यद्यपि अपहत पापत्वादि असंभवो जीवे स्पष्ट एव। तो तर्हि यदि आकाश भूताकाशादिवत् इहापि असंभवात् इति पक्षः जीवेपि यथावत् सुसंगतं तत्र जीवेपि अतः पापमत्वादि न भवति, किंतु एकस्मिन् ये अवच्छेदवाद प्रक्रियायां जीवनानात्वे नानात्वपक्षे सैव यथानेन प्रोक्तं धर्मोत्कर्षात् ज्ञानजीवस्य तत् अपहत पापत्वादिकं यथावत् वर्तते। नैनं कृता कृते तपतः मुखान्नीलं न वेति चक्रुः किमहं साध्वकरवं किमहं असाधु अकरवं। तो एवं नैनं कृता कृते तपतः इति शरीरम् उद्दिश्य न प्रोक्तम्। सूक्ष्मपुर्यष्टकं लिंग शरीराभिमानिनम् उद्दिश्य सूत्रात्मानम् उद्दिश्य अपि न प्रोक्तं। तत्रापि न संभवति, कर्तृत्वं कारणावस्थायां नैव भवति। अतएव जीवस्य एव कर्तृत्व भोक्तृत्व सुखित्व दुखित्व संसारित्वे सिद्धाते संसारित्वे सति जीव विषयकम् एवं प्रोक्त। स एव जीवः यदि यदानीं ज्ञानी भवति तदा ज्ञानी जीव पक्षे स एव ज्ञानी जीवः कथं भविष्यति। स तु हृदयाकाशे यद्वा दहराकाशे अंबरे परमेश्वरम् अभ्युपगम्य स तस्य ज्ञानित्वम् और तेनैव तस्य अपहत पापमत्वादिकं संभवति जीवावच्छिन्ने चैतन्ये। सत्यम सत्यम आचार्य। नो चेतस्य जीवस्जीवेन पुराहं किमहं साध्वगर्वं किमहं साधुना न अगर्वं। तो अस्य प्रमातृत्वं कस्य स्यात्। एवं यदि पूर्वं कृतं स्यात् इदानीं न तपति इति कृत्वा तत्सम्बन्धितया तेषां धर्माणाम् उपस्थितिरासीत्। इदानीम् आत्मबोधात् तत्सर्वं निर्गतं, नास्ति किमपि करणीयं वा कृतं वा अकृतं वा। तो अत्रैव तस्मिन् न संभवात् इति यद् अत्र काचित् बाधा आयाति श्रीकण्ठभाष्ये तस्मिन् न संभवात्। भौताकाशे तु सुस्पष्टं न संभवति अपहत पापमत्वादिकं, किन्तु जीवाकाशे अर्थात जीवावच्छिन्न चैतन्ये प्रमातरि तु एवं संभवति। यद्यपि अपहत पापमत्वादि असंभवो जीवे स्पष्ट एव। तो ये इत्यपि अस्य समाधानं शक्यते। यदि अपहत पापमत्वादीनां यदानीं जीवः परिचिन्नः जीवः इदानीं ज्ञानी भवति
अर्थात ज्ञान ज्ञान मुक्त जीव पक्षे एतेषाम् अपहतपापत्वादीनां संभवः स्पष्ट एव इत्यादि असंभवः ज्ञानी जीवे संभवः अज्ञानी जीवे असंभवः तथापि तदसंभव शंकां काचित् उद्घाट्य निराकर्तुं शंकावकाशप्रदम् इदम् अग्रिमं सूत्रम्। ज्ञानी जीवे ज्ञान प्रकाशात् धर्मोत्कर्षात् एतेषाम् अपहतपापत्वादीनां संभवः सुसंगतम् काचित् उद्घाट्य निराकर्तुं शंकावकाशप्रदम् इदं सूत्रम्। उत्तरात् चेदाविर्भूत स्वरूपस्तु अत्र उत्तरात् चेत् उत्तरत्र प्रजापति वाक्ये य आत्मा अपहत पाप्मा बिजरो मृत्युर्विशोको विजिघितसो अपिपासः सत्यकामः सत्यसंकल्पः सोन्वेष्टव्यः विजिज्ञासितव्यः स सर्वांश्च लोकान् प्राप्नोति आपनोति सर्वांश्च कामान् यस्मान् आत्मानमनुविद्य विजानाति इति जीवस्य अपहत पापत्वादिकं श्रूयते। उत्तराच्च उत्तरत्र प्रजापति वाक्ये उत्तरात्र पूर्ववाक्ये तो एवं वरम न सिद्ध्यति तदन्वेष्टव्यं सौपासितव्यः अस्मिन् तु न सिद्ध्यति किन्तु अस्य उत्तरे वाक्ये उत्तरत्र उत्तरात् चेत् आविर्भूत स्वरूपस्तु आत्मा अपहत पाप्मा विजरो मृत्युर्विशोको विजिगित्सो अविपासत् कामा सत्य संकल्पः सोन्वेष्टव्यः स विजिज्ञासितव्यः स सर्वान् लोकान् आप्नोति सर्वांश्च कामान् यस्तस्मान् आत्मानमनुविद्य विजानाति इति जीवस्य अपहत पापत्वादिकं श्रूयते। पुरा यः जीवः कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व संसारित्वादि लिप्तः तत्र लिप्तः संकुचितः सन् स एव यदानीं ज्ञानी जीवः स एव यदानीं ज्ञानी भवति तो तस्य सर्वं किम् अश्लेष विनाशौ तदधिगमे अश्लेष विनाशौ पूर्वापरयोर अघयो। तो अधिगमः अत्र तो केवलं बौद्ध रीत्या बौद्ध अवगतिः न भवितव्या। अभ्युपगमः तदधिगमे अश्लेष विनाशौ पूर्वापरयोर अघयो अश्लेष विनाशौ पूर्वापरयोर अघयो तदधिगमे अधिगमः तो मम मते तु अधिगमः स्वात्मा भेदेन अभ्युपगम एव। सत्यमाचार्य एवमेव अन्यत् किं वक्तुं शक्यते। नो चेत् येन केनापि एवम् अधिगतम् एवं विधः ब्रह्मतत्त्वम् एवं पुस्तकनिरीक्षणादिभिः अधिगतं तेन तत्क्षणात् तस्य पूर्वापरयोर अघयोः अश्लेष विनाशौ कथं भवितुम् अर्हति। नैव आचार्य। उत्तरात् चेत् आविर्भूत स्वरूपस्तु एवं जीवलक्षणम् अवस्थात्रयवर्तित्वं च श्रूयते। स एषो क्षणिपुरुषो दृश्यते येष आत्मेति होवाच। य एषो क्षणिपुरुषो दृश्यते ये छान्दोग्ये वर्तते। य एष स्वप्ने महीयमानश्चरति स एष आत्मेति होवाच। तद्यत्र एतद् सुप्तः समस्तः संप्रसन्नः स्वं न विजानाति येष आत्मा इति होवाच। तत्र संप्रसादः आत्मा एव संप्रसादः सुषुप्त्यवस्था एव तत्र यत्र नितरां प्रसीदति संप्रसाद सम्यक् प्रसीदति आत्मविद्। यद्यपि तत्र कारिकासु तु एवं न लिखितं तथापि ये गौडपादकारिकायाम् अन्यथा गृह्णतः स्वप्नो निद्रा तत्त्वमजानतः विपर्यासे तयो क्षीणे तुरीयं पदमश्नुते। अन्यथा ग्रहणं भवति जागृत स्वप्नयोः अन्यथा अग्रहणं भवति सुषुप्त्यवस्थायाम्। एषु प्रक्षीणेषु तुरीयं पदमश्नुते अर्थात् सुसंविधाकारतया तत्र भवति संप्रसादः। किन्तु अत्र यतो हि विक्षेपः सर्वाधिकं सुषुप्ति और जागृत अवस्थायां भवति तत्र अन्यथा ग्रहणं भवति अग्रहणं भवति सुषुप्त्यवस्थायाम्। और यतो हि आत्मनः अग्रहणं तत्र प्रमेयस्य
प्रमेयजातस्य इदन्तायाः अग्रहणं सुषुप्त्यवस्थायां भवति। अतैव संप्रसादः नाम तत्र आयासवर्ज्या अवस्था, तत्र निरायासतया अवस्थितिर्भवति। अतैव उपनिषत् प्रक्रियासु सुषुप्ति अवस्था एव संप्रसादः। यद्यत्रैतत् प्रसुप्तः समस्तः संप्रसन्नः स्वं न विजानाति एष आत्मा इति होवाच। स्वं न विजानाति, अत्र सुषुप्ति कारणावस्थायाम् अन्याश् अपि न जानाति। नात्मानं न पराश्चैव न सत्यं नापि चानृतम्। ये किं वर्तते कारिकायां नाभ्यासेन विस्मारितम् अस्माभिः सर्वम्। न सत्यं चापि नानृतम्। तत्प्रज्ञानमितीरितम्। एवं न किञ्चिदवेदेशम् इति तु अस्ति एव। न किंचित अवेदिशं सुखमहम स्वाप्सं न किंचित अवेदिशं। जीवलक्षणम् अवस्थात्रयवर्तित्वं च श्रूयते। ये जीवलक्षणम् अपि केचित् सुशास्त्रेषु अवस्थात्रयं जीवस्य भवति। श्रीमद्भागवतस्य एकस्मिन् स्कन्धे चित्तस्य भवति, क्वचित् तु अवस्थात्रयाणां तत्र भवति चिदाभासस्य। माया प्रमातुः तत्र चिदाभासस्य चिदाभासस्य प्रमातुरेव अवस्थात्रयं भवति। आत्मनि तु अवस्थानां नास्ति कश्चित् भेदः। तो अत्रैव जीवस्य एव इति पक्षः श्रीकण्ठाचार्येण समर्थितं। जीवलक्षणम् अवस्थात्रयवर्तित्वं च श्रूयते। य एषु क्षणिपुरुषो दृश्यते येष आत्मा इति होवाच। य एष स्वप्ने महिमाश्चरति एष आत्मा इति होवाच। यदि अत्र एतत् प्रसुप्तः समस्तः संप्रसन्नः स्वं न विजानाति एष आत्मा इति। अत्र संप्रसन्नः सुषुप्त्यवस्थायाः यादृशम् औपनिषत् अर्थः अत्र स्वीक्रियते। सुषुप्त्यवस्था स्वम् अपीतो भवति। स्वपिति नाम स्वम् अपीतो भवति। यदानीम् आत्मसंस्थः भवति तदानीं भवति सुषुप्तिः। यस्य नैरुक्तिको अर्थः स्वपिति अवस्थायां। नो चेत् सर्वो जनाः सुषुप्तः अपि कथं न मुक्तः। सत्यमाचार्य। प्रसुप्त एव येष स्वप्ने महिमा नश्चरति एष आत्मा इति होवाच। ततः स एवयं भवितुमर्हति इति चेत् न सारमेतत्। यदि अत्र एतत् सुसुप्तः समस्तः संप्रसन्नः स्वं न विजानाति एष आत्मा इति होवाच इति ततः स एव अयं भवितुमर्हति इति चेत् न सारमेतत्। निज अनादि कर्म कलंक संबंध घटित कलेवर अतिरोहित पाप्मा अपहत पाप्मादिको जीवः परम ज्योतिरूपसंपत्य पश्चादाविर्भूत स्वरूपः आविर्भूत अपहत पापमत्वादिको अत्र प्रतिपाद्यते न संसारी जीवः। मुद्र अस्मिन् प्रक्रियायां जीवशिवः और परमशिवः एवं जीवस्य एव ज्ञानी प्रबुद्ध ज्ञानी जीवस्य अज्ञानी जीव विषयम् एतत् प्रोक्तम्। प्रबुद्ध जीव विषयः तस्य स एव प्रबुद्ध जीवः परम ज्योति रूपेण अभिसंपत्यानीति पश्चाद आविर्भूत स्वरूप आविर्भूत अपहत पापमत्वादिको अत्र प्रतिपाद्यते न संसारी। दहराकाशस्तु स्वाभाविक अतिरोहित तत्तत् कल्याण गुण इति न बद्धो मुक्तो वा अत्र दहराकाशः। दहराकाशे बंध मोक्षौ न विद्येते नित्य मुक्तस्य चात्मनः। प्रपंचो यदि विद्येत निवर्तेत न संशयः माया मात्रमिदं सर्वम् अद्वैतं परमार्थतः। सत्यमाचार्य। दहराकाशस्तु स्वाभाविक अतिरोहित तत्तत् कल्याण गुण इति न बद्धो मुक्तो वा। वस्तुतः ये बंध मोक्ष कल्पना यद्भवति तत् केवलं ज्ञानी जीवस्य एव भवति। जीवः बद्धः
जीवः मुक्तः। जीवः यदि तत्र अनृतेन आहारः ब्रह्म गच्छति किन्तु न विन्दते, गच्छन्नपि न वृन्दते, अनृतेन एव अनृतेन प्रत्यूढः, एवमेव कारणावस्थाम् आपन्नः अपि यावत् गुरुशास्त्रसज्जनसम्पर्केण स्वात्मा भेदेन स्वप्रकाशात्मना स्वसंविदाकारतया स्वात्मानं न जानाति तावत् स तु किं भवति, स्वप्ने जागृति वा येष पुरुषो माया परिभ्रामिता। कदाचित् स्वपिति कदाचित् स्वप्नम् लोकते कदाचित् जागर्ति। एवं जागृत स्वप्न सुषुप्तादिषु अविद्याकामकर्मभिः प्रेरितः स तु घड़ीयन्त्रन्यायेन चलत्येव। तस्य तु परमज्योतिः उपसंपत्तिः कथमपि न सिद्ध्यति। तो एवं ततः परतरः ज्योतिः पश्चादाविर्भूत स्वरूपः आविर्भूत अवधपापत्वादिको अत्र प्रतिपाद्यते न संसारे। अत्र कि निधिध्यासनेनपि न भवति। पाशुपतदर्शने श्रवणं मननं निधिध्यासनं तदनन्तरं भवति साक्षात्कारः। एवम् आचार्य, एवम्। दहराकाशस्तु स्वाभाविकातिरोहित तत्तत्कल्याणगुण इति न बद्धो मुक्तो वा दहराकाशः अन्यार्थश्च परामर्शात्। तो अस्य अन्य अर्थे अर्थात् जीव अर्थे अस्य परामर्शः स्यात्। स्वेन रूपेण विनिष्पद्यते। जीवस्य दहराकाशनिर्दिष्टेन परवस्तुना सम्पद्य स्वरूपाविर्भावो अभिधीयते। अस्य शिवार्गमणि दीपिकां स्वः विचारयिष्यामः। चिद्गगन चंद्रिका सम्यक अधिगंतुं शक्यते बॉबी जी? नहीं। किंचित जायते स्वामी। किंचिदेव पर्याप्तम्। इतोपि किंचित् ततोपि किंचित् स्वल्पं स्वल्पं। सर्वादौ अस्य पदसंगतिः अपेक्षते। श्लोकानां किमपेक्षते? पदसंगति। पदसंगति। यथा ग्राह्यमत्र पुरतो हरन्ति ते। पठ्यताम्। ग्राह्यमत्र पुरतो हरन्ति ते। श्लोक संख्या का वर्तते स्वामी जी? 40 खड् 40 ग्राह्यमत्र पुरतो हरन्ति ते। ग्राह्यमत्र पुरतो हरन्ति ते। यत्पृथग् ग्रहणमप्यसुं ततः। यत्पृथग्ग्रहणमप्यसुं ततः। ग्राहकांश्च वरदे मरीचयः। ग्राहकांश्च वरदे मरीचयः। तास्त्वदर्पितजगद्विजृम्भणाः। तास्त्वदर्पितजगद्विजृम्भणाः। अस्मिन् कालाग्निरुद्रकाली इति दिव्याः स्वरूपं स्तूयते। कालाग्निरुद्रः भवति। कालाग्निरुद्र नाम प्रथमं भवनं। तस्मिन् भवने तमपि कालाग्निरुद्रः लयमेति यस्यां सच कालाग्निरुद्रः सम्पूर्णं मध्वपचं प्रपञ्चं भस्मसात् कृत्वा स्वयं दिव्यां लयमेति अतएव दिव्याः अभिधानम् एव कालाग्निरुद्रकाली इति जातम्। अस्य पदसंगति एवं भवति। हे वरदे, हे वरदे, त्वदर्पित ग्राहक मरीचयः, त्वदर्पित जगद्विजृम्भणाः मरीचयः, ग्राहकांश्च ग्रहणमपि अप्सुं ततः अप्सुमपि ग्रहणमपि असुमपि ततः ग्राह्यम् अत्र पुरतः ते हरन्ति। एवं किम ये कविता वर्तते काव्यम्। अस्य गद्यरूपेण यथा गद्यरूपेण विलिख्यते तस्य नाम भवति पदसंगति अन्वयः। तो हे वरदे ते ते ग्रहणं पृथग्ग्रहणं ग्राह्यं पुरतो ग्राह्यं तदनन्तरं ग्रहणं और ततः असुं ते इत्यस्य मरीचयः हरन्ति। कीदृश्यः मरीचयः?
जगद विजृंभणा की पुनः कीदृश्या ताः त्वदर्पित जगद विजृंभणा त्वयि अर्पिताः तो जगद विजृंभणा मरीचयः रश्मयः विमर्श रश्मयः या भी जगद विजृंभणा जगत्याः जगति सृज्यते ताभिरेव किं क्रियते ग्राह्यं हरन्ति ग्रहणं हरन्ति और ग्राहकान् हरन्ति। ग्राह्यं किम ये शब्दस्पर्श रूपादि विषयाः ग्राह्यम और ग्रहणम इंद्रियेभ्यः यथा इंद्रियाणां ये इंद्रियेभ्यः कर्ण त्रयोदशकरणेभ्यः यत्किमपि गृह्यते तद्भवति ग्राह्यम ग्रहणम और ग्राहकाः ते येषाम् अनुरूपं तदनुरूप ग्राह्य ग्राहक भावात् तदनुरूप ग्राह्य ग्राहक भावात् प्रतिविज्ञानदे वर्तते तदनुरूप ग्राह्य ग्राहक भावात् तन्नाना अनुरूप ग्राह्य ग्राहक भावात् तन्नानात्वं कथं भवति ग्राह्य ग्राहक तारतम्येन ग्राहकान् अतएव ग्राहकान् यतो हि ग्राहकः एकः तथापि ग्राह्य और ग्रहण व्यपेक्षया ग्राहकानां बहुवचनं प्रयुक्तम्। हे वरदे तव मरीचयः ताः त्वदर्पित जगद विजृंभणाः तव मरीचयः ते पुरतः ग्राह्यं हरन्ति यत् पृथक ग्रहणं हरन्ति और अपि असुम प्राणान् हरन्ति ग्राहकान् हरन्ति। तो एवं ग्राह्य ग्राहक तर्हि एव प्रोक्तं ग्राह्य ग्राहक संवित्ति सामान्या सर्वदेहिनां योगिनां तु विशेषोत्र विषये सावधानता। ग्राह्य ग्राहक वित्ति सर्वो अहं चैत्रः मैत्रः पुरोवर्तिनं घटं चक्षुरादीन्द्रियेभ्यः गृह्णामि इति सर्वेषां लौकिकानां हालिक जांगलिक पांसुलोपादानां सर्वेषां प्रतीतिः भवति एव। किन्तु योगिनां विशेषः योगिनः ग्राह्य ग्राहक संवित्तिः तत्र ग्राह्य ग्राहक संवित्तिः योगिनां विशेषः भवति तत् एवं विधा विशेषतया ग्राह्य ग्राहक संवित्तिर्भवति यत् त्वयि तदर्पित त्वयि त्वदर्पित जगद विजृंभणा मरीचयः ग्राहकान् ग्रहणं तत्र प्राणानां सह ग्रहणम् अपि असुं ततः ग्राह्यमत्र पुरतो ग्राह्यम् अपि ग्राह्य ग्रहण ग्राहकाश्च हरन्ति स्वस्मिन् प्रविलापयन्ति। क्यों जी स्पष्टं भवति? जी स्पष्टं भवति स्वामी। इदानीं करवीर नामक पुरा किमासीत् कालाग्नि प्रलयाग्नि कालाग्निरुद्रकाली जी इदानीं महाकालकाली वर्तते। प्रलयाग्निरुद्रकाली वीरावली क्रमस्तोत्रे लिखितं कालाग्निरुद्रः लयमेति यस्यां महाकालकाल्यां कालीं महाकालमलं ग्रसन्ति महाकालम् अपि अलं ग्रसन्ति महाकालस्य अलङ्ग्रासः उद्योग अवभासन चरवण अलङ्ग्रासः महाकालम् अलङ्ग्रसति महाकालं भवति काल तत्र कालः क्व वर्तते कालः भवति अस्मिन् समनीयवस्थायां कालपाशैः सहस्रैः जीवः अणुः समनीयवस्थायां निबद्धः भवति ततः आकृष्य कालातीते या स्थापयति तस्याः नाम कालकर्षिणी सा भगवती कालकर्षिणी महाकालम् अपि अलं ग्रसति महाकालस्य महाकालं सम्पूर्णं ग्रसति तं च काली ग्रसति। अहमन्नम् अहमन्नादो अहमन्नादः अहं श्लोक अहम् अन्नादो अहम् किम् अहं मदवि अहं श्लोक कृत अहमस्मि प्रथमजारतास्य अमृतस्य नाभाये यो माददाति स एव अत्ता तत्र उक्तम् अहम् अन्नमदन्तम् अदमि अहमन्नम् अदन्तम् अदमि यः अन्नम् अत्ति भक्षयति तमहं भक्षयामि। तो यहाँ भी
संपूर्णम् अन्नरूपेण महाकालः यस्य ब्रह्म च क्षत्रं च उभये भवत ओदनं यद्वा तत्र प्रोक्तं मृत्युर्यस्योपसेचनं तादृशं महाकालम् अपि या ग्रसति अदन्तं वदमि। तो अदन्तम् अत्ति नाम महाकालः तमपि यः आत्मसात् करोति कालीं महाकालमलं ग्रसन्तीं अस्याः देव्याः अस्य स्वरूपस्य महाकविना अस्मिन् श्लोके अभ्यर्थनं कृतं। यः श्मशानयः भूतघस्मरे यः शंशानयः भूतघस्मरे रज्यतेऽम्बकरवीरनामनि रज्यतेऽम्बकरवीरनामनि ग्राहकं ग्रससि तं श्रुतं महा ग्राहकं ग्रससितं श्रुतं महा कालमप्य असुहुताश दुर्ग्रह। कालमप्यसुताश दुरग्रह। हे अम्ब भूतघस्मरे यः श्मशान इह करवीर नामनि श्मशाने यः रज्यते कः रज्यते महाकालः। महाकालः तो ये भूतघस्मरे तत्र भूतप्रेतानां अत्र प्रसङ्गः नास्ति। पंचभूतानां यत्र विलयः भवति पृथ्वी यातु पृथ्वी अप्सु आपः वह्नौ वह्निः क्व मारुति वायुः आकाशे आकाशः मनसि मनः बुद्धौ बुद्धिः अव्यक्ते अव्यक्त महत्तत्वे महत्तत्वम् अव्यक्ते अव्यक्तात् परतरे भगवती स्वयं अव्यक्त रूपी अव्यक्तात् परतरे यत् भवति यत्र महाभूतानां भूतानि अश्नीयन्ते। कः अश्नाति महाकालः। महाकालः करवीरनामनि श्मशाने यत् रज्यते तत्र अतीव सुप्रसन्नः नृत्यति। श्मशानेष्वा क्रीडः क्रीडापरः करवीरनामक श्मशान विषये। करवीरः भवति स्वच्छन्दतन्त्रे करवीरः उज्जयिनी करवीरः काशी अन्यः एवं विधा अष्टानां श्मशानानां निरूपणं तत्र उल्लेखः वर्तते स्वच्छन्दतन्त्रे तत् सर्वेभ्यः अस्माभिरधीतमेव। अष्टश्मशानेषु एकः करवीरनाम श्मशानं वर्तते। तत्र भूतघस्मरे करवीरनाम श्मशाने सर्वेषां भूतानां विलयः जायते। तत्र यः रज्यते यः महाकालः भूतेषु अनवच्छिन्नः सन्नतीव प्रमोदते। ग्राहकं ग्रससि तं श्रुतं महाकालमपि तत्र ग्राहकं ग्रससि। ग्राहकं तत्र केन तत्र ग्राहकः कः महाकालः। पंचमहाभूतान् यः ग्रसति स तु ग्राहकः तमपि या ग्रसति तं श्रुतं महाकालम् अपि तत् पंचमहाभूतानां ग्राहकं यन् महाकालं या ग्रससि या भवती ग्रससि तं श्रुतं महाकालम् अपि असु हुताश दुर्ग्रह। यत्र श्रुतम् एव तस्य केवलम् आगमवाक्येभ्यः गुरुवाक्येभ्यः केवलं श्रवणम् एव दीयते तस्य शास्त्र प्रत्यक्षम् एव कर्तुं शक्यते। नो चेत् प्रलय साक्षिणी या वृत्तिः भगवत्या या चित्शक्तिः प्रलयस्य साक्षिणी तं कः साक्षी कर्तुं शक्नोति। अत एव श्रुतम् इति पदं युक्तं। तं श्रुतं महाकालम् अपि असु हुताश दुर्ग्रहम्। असुः प्राणानां यत्र प्राणिभक्षक श्मशानाधिपदं ग्रसति श्मशानाधिपं महाकालं ग्रसति प्राणापहारपूर्वकं तस्य प्राणाः तस्मिन्नेव प्रविलीयन्ते। प्राणाः ईदृशं समस्त जगतीम् आत्मसात् कर्तुम् उद्यतः महाकालः अपि यया ग्रस्यते सा भवती एव भवितुम् अर्हति। अन्यस्य कस्यापि देवतायाः सामर्थ्यं तत्र नास्ति। करालं यत्क्षैलं कवलति कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा। शाक्तपक्षे सौन्दर्यलहर्याः शाक्तपक्षे पक्षात् अपि अस्य क्रियते किम् अर्थानुसन्धानं। शैवपक्षेऽपि क्रियते उभयोः यामलपक्षेऽपि क्रियते।
तो शाक्त पक्षे केवलं भगवत्या ताटंक चालने झणकारे तारे प्रतिवचनमाचष्टैव ते श्रुत्याः केवलं तत्र ईषत् कर्ण तत्र प्रतिवचन इत्यादि रीत्या कर्णयोः ताटङ्कयोः ईषत् चालनेनैव सम्पूर्णं जगत्याः ध्वंसादिकं भवति। विनाशं कीनाशो व्रजति धनदो याति निधनं वितन्द्रा माहेन्द्री विततिरपि संवीलितदृशा महासंहारेऽस्मिन् विलसति सति त्वत्पतिरसौ न शम्भोस्तन्मूलं तव जननि ताटङ्कमह्यो। शम्भो अपि तन्मूलं नास्ति, शम्भोः अपि त्वया दत्तैश्वर्यं त्वया एव अमृतभावं प्रापितः शम्भोः तन्मूलं। ललितोपाख्याने तु भगवत्या स्वतेजसा महाकामेश्वरः उत्पादितः। महाकामेश्वरं ललिता महात्रिपुरसुन्दरी स्वतेजसा महाकामेश्वरम् उत्पाद्य तेन रिरंसति। अतीव गोपनीयं तन्त्ररहस्यं वर्तते, यस्य कस्यापि पुरतः उद्घाटनेन महत् प्रत्यवायः भवति इति शास्त्रेषु लिखितं। प्राकट्यात् निरयः। तो तत्र महाकालम् अपि सम्पूर्णं या स्वस्मिन् प्रविलापयति, यद् स्वतः एव तं निर्माय तं स्वस्मिन् प्रविलापयति, तेन महाकालेन जगदीं नाशयित्वा करवीरनामक श्मशाने क्रीडारतः अतीव प्रहृष्टं महाकालं स्वस्मिन् प्रविलापयति इत्येव भगवत्याः महिमानं कः नाम अतिशेरति। किं एक तत्र चण्ड्यां विवर्तते, काते स्तुतिस्तव्यपरा परोक्तिः, ते स्तुतिस्तव्यपरा अपरा का उक्तिः न कापि इत्यर्थः। अथ इदानीं दिक्चर्यौ खेचर्यौ संहारक्रमं वर्णयन् मात्र वैभव प्रकर्षं दर्शयति। तत्र महाकालकाली इत्यस्य आदौ संवर्त किं कालाग्निरुद्रः, कालाग्निरुद्रकाली, महाकालकाली, इदानीं कालाग्निरुद्रकाली, तदनन्तरं संहारकाली, इदानीं महाकालकाल्याः निरूपणं क्रियते महाकविना। दिग्चरी दशसु दिक्षु या बहिः, दिक्चरी दिशसु दक्षया बहिः, तत्तदिन्द्रियमयी शुजृम्भते, तत्ततीन्द्रियमयी शुजृम्भते, अन्तरम्बकरणत्रये च या, अन्तरम्बकरणेत्रये च या, खेचरी गलसिते च त्वत्प्रिये। खेचरी गलसिते च तत्प्रिये। दिक्चरी खेचर्योः संहारक्रमः अत्र वर्तते। आदौ परिभाष्यते श्लोकार्धेन पूर्वार्धेन। दिक्चरी नाम किं? दशसु दिक्षु चरति इति दिक्चरी। बहित्तदिन्द्रियमयीषु, तदिन्द्रियमयीषु शब्दस्पर्शरूपरसगन्धवाक्पाणिपादोपस्थपायु इन्द्रियरूपेण त्वं दश दिक्षु विजृम्भते। और अंतरम्बकरणत्रये मन बुद्धि अहंकार इति करणत्रय रूपेण अभ्यंतरे पूर्वार्धे बहिः दिक्षु दश इंद्रिय रूपेण चरसि संचरति, और अंतरम्ब अर्थात अभ्यंतरे करणत्रये मन बुद्धि अहंकार रूपे या चरसि खेचरी गलसिते च त्वत्प्रिये। खेचर्याम् अंतःकरणे करणत्रये दिक्षु संचरन्त्याः सविषयायाः तत्र विलयः जायते। अभ्यन्तरे अस्य विस्तरः श्वः विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने घनस्वात्म परमार्थाभासिने। प्रणम्यन्ते स्वामी। ओम नमो नारायण। प्रणम्यन्ते स्वामीचरण। प्रणम्यन्ते स्वामीचरण। नारायण।